अथ श्रीललिता पञ्चरत्नस्तोत्रम् प्रातः स्मरामि ललिता वदनारविन्दं बिम्बादरं हृतुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलभाळदेशं प्रातर्भजामि ललिता भुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेषु चापकुसुमेषु श्रीनिदधानां प्रातर्नमामि ललिता चरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपोतं पद्मासनादिसुरनायक पूजनीयं पद्माङ्कुशध्वज सुदर्शनलाञ्छनाढ्यम् प्रातस्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूरां प्रातर्वदामि ललिते तव पुण्यनामा कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यश्लोकपञ्चकमिदं ललिताम्बिकाया सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता जतिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्।